श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 14-तमः सर्गः। मन्दोदरीविलापः विभीषणेन रावणसंस्कारः। तासां विलपमानानां तथा राक्षसयोषितां ज्येष्ठा पत्नी प्रिया दीना भर्तारं समुदैक्षता। दशग्रीवं हतं दृष्ट्वा रामेणाचिन्त्य कर्मणा पतिं मन्दोदरी तत्र कृपणा पर्यदेवयत्। ननु नाम महाभाग तव वैश्रवणानुजा क्रुद्धस्य प्रमुखे स्थातुं त्रस्यत्यपि पुरन्दरः। ऋषयश्च महीदेवाः गन्धर्वाश्च यशस्विनः ननु नाम तवोद्वेगात् चारणाश्च दिशो गताः। सत्वं मानुषमात्रेण रामेण युधि निर्जितः नाव्यपत्रपसे राजन् किमिदं राक्षसर्षभा। कथं त्रैलोक्यमाक्रम्य श्रिया वीर्येण चान्वितम् अविषह्यं जघान त्वां मानुषो वनगोचरः। मानुषाणाम् अविषये चरतः कामरूपिणः विनाशस्तव रामेण संयुगेनोपपद्यते। न चैतत्कर्म रामस्य श्रद्दधामि च मुमुखे सर्वतः समुपेतस्य तव तेनाभिमर्शनम्। यदैव च जनस्थाने राक्षसैर्बहुभिर्वृतः खरस्तव हतो भ्राता तदैवासौ न मानुषः। यदैव नगरीं लङ्कां दुष्प्रवेशां सुरैरपि प्रविष्टो हनुमान् वीर्यात् तदैव व्यथिता वयम्। यदैव वानरैर्घोरैः बद्धः सेतुर्महार्णवे तदैव हृदयेनाहं शङ्के रामम् अमानुषम्। अथवा रामरूपेण कृतान्तः स्वयमागतः मायां तव विनाशाय विधाय प्रतितर्किताम्। अथवा वासवेन त्वं धर्षितोऽसि महाबल वासवस्य कुतः शक्तिः त्वां द्रष्टुमपि संयुगे। व्यक्तं येष महायोगी परमात्मा सनातनः अनादिमध्यनिधनः महतः परमो महान्। तमसः परमो धाता शङ्खचक्रगदाधरः श्रीवत्सवक्षा नित्यश्रीः अजय्यः शाश्वतो ध्रुवः। मानुषं वपुरास्थाय विष्णुः सत्यपराक्रमः सर्वैः परिवृतो देवैः वानरत्वमुपागतैः। सर्वलोकेश्वरः साक्षात् लोकानां हितकाम्यया स राक्षसपरिवारं
हतवांस्त्वां महाद्युतिः इन्द्रियाणि पुरा जित्वा जितं त्रिभुवनं त्वया स्मरद्भिरिव तद्वैरम् इन्द्रियैरेव निर्जितः क्रियताम् अविरोधश्च राघवेणेति यन्मया उच्यमानो न गृह्णासि तस्येयं व्युष्टिरागता अकस्माच्चाभिकामोऽसि सीतां राक्षसपुङ्गव ऐश्वर्यस्य विनाशाय देहस्य स्वजनस्य च अरुन्धत्या विशिष्टां तां रोहिण्याश्चापि दुर्मते सीतां दर्शयतामान्यां त्वया ह्यसदृशं कृतम् वसुधायाश्च वसुधां श्रियः श्रीं भर्तृवत्सलां सीतां सर्वानवद्याङ्गीम् अरण्ये विजने शुभाम् आनयित्वा तु तां दीनां छद्मनात्मस्वदूषण अप्राप्य चैव तं कामं मैथिली संगमे कृतम् पतिव्रतायास्तपसा नूनं दग्धोऽसि मे प्रभो तदैव यन्न दग्धस्त्वं धर्षयंस्तनुमध्यमाम् देवा बिभ्यति ते सर्वे सेन्द्राः साग्निपुरोगमाः अवश्यमेव लभते फलं पापस्य कर्मणः घोरं पर्यागते काले कर्ता नास्त्यत्र संशयः शुभकृत् शुभमाप्नोति पापकृत् पापमश्नुते विभीषणः सुखं प्राप्तः त्वं प्राप्तः पापमीदृशम् सन्त्यन्याः प्रमदास्तुभ्यं रूपेणाभ्यतिकास्ततः अनङ्गवशमापन्नः त्वं तु मोहान्न बुध्यसे न कुलेन न रूपेण न दाक्षिण्येन मैथिली मयाधिका वा तुल्या वा त्वं तु मोहान्न बुध्यसे सर्वधा सर्वभूतानां नास्ति मृत्युरलक्षणः तव तावदयं मृत्युः मैथिलीकृतलक्षणः सीतानिमित्तजो मृत्युः त्वया दूरादुपाहृतः मैथिली सह रामेण विशोका विहरिष्यति अल्पपुण्यात्वहं घोरे पतिता शोकसागरे कैलासे मन्दरे मेरौ तथा चैत्ररथे वने देवोद्यानेषु सर्वेषु विहृत्य सहिता त्वया विमानेनानुरूपेण याम्यतुलया श्रिया पश्यन्ति विविधान् देशान् तांश्चित्रस्रगम्बरा भ्रंसिता कामभोगेभ्यः सास्मि वीरवधात् तव सैवान्येवास्मि संवृत्ता धिग्राज्ञां चञ्चलाः श्रियः हा राजन् सुकुमारं ते शुभ्रूसुत्वक् समुन्नसम् कान्तिश्रीद्युतिभिस्तुल्यं
इन्दुपद्मदिवाकरैः किरीटकूटोज्ज्वलितं ताम्रास्यं दीप्तकुण्डलं मदव्याकुललोलाक्षं भूत्वा यत् पानभूमिषु विविधस्रग्धरं चारु वल्गुस्मितकथं शुभं तदेवाद्यतवेदं हि वक्त्रं न भ्राजते प्रभो। रामसायकनिर्भिन्नं सिक्तं रुधिरविस्रवैः विशीर्णमेदो मस्तिष्कं रूक्षं स्यन्दनरेणुभिः। हा पश्चिमा मे सम्प्राप्ता दशा वैधव्यकारिणी या मयासीन्न सम्बुद्धा कदाचिदपि मन्दया। पिता दानवराजो मे भर्ता मे राक्षसेश्वरः पुत्रो मे शक्रनिर्जेता इत्येवं गर्विता भृशम्। द्रुप्तारिमर्दनाः शूराः प्रख्यातबलपौरुषाः अकुतश्चिद्भयानाथाः ममेत्यासीन्मतिर्दृढा। तेषामेवं प्रभावानां युष्माकं राक्षसर्षभ कथं भयमसम्बुद्धं मानुषादिदमागतम्। स्निग्धेन्द्रनीलनीलं तु प्रांशुशैलोपमं महत् केयूराङ्गदवैडूर्यमुक्तादामस्रगुज्ज्वलम्। कान्तं विहारेष्वधिकं दीप्तं सङ्ग्रामभूमिषु भात्याभरणभाभिर्यत् विद्युद्भिरिवतो यदः। तदेवाद्य शरीरं ते तीक्ष्णैर्नैकैः शरैश्चितं पुनर्दुर्लभसंस्पर्शं परिष्वक्तुं न शक्यते। स्वाविदः शललैर्यद्वत् बाणैर्लग्नैः निरन्तरं स्वर्पितैर्मर्मसु भृशं सञ्छिन्नस्नायुबन्धनम्। क्षितौ निपतितं राजन् स्यावं रुधिरसच्छवी वज्रप्रहाराभिहतः विकीर्ण इव पर्वतः। हा स्वप्नः सत्यमेवेदं त्वं रामेण कथं हतः त्वं मृत्योरपि मृत्युस्याः कथं मृत्युवशं गतः। त्रैलोक्यवसुभोक्तारं त्रैलोक्योद्वेगदं महत् जेतारं लोकपालानां क्षेप्तारं शङ्करस्य च। द्रुप्तानां निग्रहीतारम् आविष्कृतपराक्रमं लोकक्षोभयितारं च नादैर्भूतविराविणम्। ओजसा द्रुप्तवाक्यानां वक्तारं रिपुसन्निधौ स्वयूथभृत्यवर्गाणां गोप्तारं भीमकर्मणाम्। हन्तारं दानवेन्द्राणां यक्षाणां च सहस्रशः निवातकवचानां च सङ्ग्रहीतारमीश्वरम्। नैकयज्ञविलोप्तारं त्रातारं स्वजनस्य च धर्मव्यवस्थाभेत्तारं मायास्रष्टारमाहवे।
देवासुरनृकन्यानाम् आहर्तारं ततस्ततः शत्रुस्त्रीशोकदातारं नेतारं स्वजनस्य च लङ्काद्वीपस्य गोप्तारं कर्तारं भीमकर्मणाम् अस्माकं कामभोगानां दातारं रथिनां वरम् एवं प्रभावं भर्तारं दृष्ट्वा रामेण पातितं स्थिरास्मि या देहमिमं धारयामि हतप्रिया शयनेषु महार्हेषु शयित्वा राक्षसेश्वरा इह कस्मात् प्रसुप्तोऽसि धरण्यां रेणुपाटलः यदा मे तनयः शस्तः लक्ष्मणेनेन्द्रजिद्युधि तदास्म्यभिहता तीव्रम् अद्य त्वस्मिन्निपातिता नाहं बन्धुजनैर्हीना हीनानाथेन तु त्वया विहीना कामभोगैश्च शोचिष्ये शाश्वतीः समाः प्रपन्नो दीर्घमध्वानं राजन्नद्यासि दुर्गमं नय मामपि दुःखार्तां न जीविष्ये त्वया विना कस्मात् त्वं मां विहायेह कृपणां गन्तुमिच्छसि दीनां विलपितैर्मन्दां किं वा मां नाभिभाषसे कस्मात् त्वं मां विहायेह कृपणां गन्तुमिच्छसि निर्गतां नगरद्वारात् पद्भ्यामेवागतां प्रभो पश्येष्टदारांस्ते भ्रष्टलज्जावकुण्ठितान् बहिर्निष्पतितान् सर्वान् कथं दृष्ट्वा न कुप्यसि अयं क्रीडासहायस्ते नाथ लालप्यते जनः न चैनमाश्वासयसे किं वा न बहुमन्यसे यास्त्वया विधवा राजन् कृतानैकाः कुलस्त्रियः पतिव्रता धर्मपराः गुरुशुश्रूषणे रताः ताभिः शोकाभितप्ताभिः शप्तः परवशं गतः त्वया विप्रकृताभिर्यत् तदा शप्तं तदा गतम् प्रवादः सत्य एवायं त्वां प्रतिप्रायशो नृपा पतिव्रता नाम्ना कस्मात् पतन्त्यश्रूणि भूतले कथं च नाम ते राजन् लोकान् आक्रम्य तेजसा नारी चौर्यम् इदं क्षुद्रं कृतं शौण्डीर्यमानिना अपनीयाश्रमाद्रामं यन्मृगच्छद्मना त्वया आनीता रामपत्नी सा तत् ते कातर्यलक्षणम् कातर्यञ्च न ते युद्धे कदाचित् संस्मराम्यहम् तत्तु भाग्यविपर्यासात् नूनं ते पक्वलक्षणम् अतीतानागतार्थज्ञः वर्तमानविचक्षणः मैथिलीम् आहृतां दृष्ट्वा ध्यात्वा निःश्वस्य चायतम्
सत्यवाक् स महाभागः देवरो मे यदब्रवीत् सोऽयं राक्षसमुख्यानां विनाशः पर्युपस्थितः। कामक्रोधसमुत्थेन व्यसनेन प्रसङ्गिना निर्वृत्तस्त्वत्कृतेनर्थः सोऽयं मूलहरो महान्। त्वया कृतमिदं सर्वम् अनाथं रक्षसां कुलं न हि त्वं शोचितव्यो मे प्रख्यातबलपौरुषः। स्त्रीस्वभावात्तु मे बुद्धिः कारुण्ये परिवर्तते सुकृतं दुष्कृतं च त्वं गृहीत्वा स्वां गतिं गतः। आत्मानम् अनुशोचामि त्वद्वियोगेन दुःखिता सुहृदां हितकामानां न श्रुतं वचनं त्वया भ्रातॄणां चापि कार्ष्ण्येन हितं उक्तं त्वया नघ। हे त्वर्थयुक्तं विधिवत् श्रेयस्करमदारुणं विभीषणेनाभिहितं न कृतं हेतुमत्वया। मारीचकुम्भकर्णाभ्यां वाक्यं मम पितुस्तदा न श्रुतं वीर्यमत्तेन तस्येदं फलमीदृशम्। नीलजीमूतसङ्काश पीताम्बरशुभाङ्गद स्वगात्राणि विनिक्षिप्य किं शेषे रुधिराप्लुतः प्रसुप्त इव शोकार्तां किं मां न प्रतिभाषसे। महावीर्यस्य दक्षस्य संयुगेष्वपलायिनः यातु धानस्य दौहित्रं किं च मां नाभ्युदीक्षसे। उत्तिष्ठोत्तिष्ठ किं शेषे प्राप्ते परिभवे नवे अद्य वै निर्भया लङ्कां प्रविष्टाः सूर्यरश्मयः। येन सूदयसे शत्रून् समरे सूर्यवर्चसा वज्रो वज्रधरस्येव सोऽयं ते सततार्चितः। रणे शत्रुप्रहरणः हेमजालपरिष्कृतः परिघो व्यवकीर्णस्ते बाणैश्छिन्नः सहस्रधा। प्रियामिवोपगूह्य त्वं शेषे समरमेदिनीम् अप्रियामिव कस्माच्च मां नेच्छस्यभिभाषितुम्। धिगस्तु हृदयं यस्याः ममेदं न सहस्रधा त्वयि पञ्चत्वमापन्ने फलते शोकपीडितम्। इत्येवं विलपन्त्येव बाष्पव्याकुललोचना स्नेहावस्कन्नहृदया देवी मोहम् उपागमत्। कश्मलाभिहता सन्ना बभौ सा रावणोरसि सन्ध्यानुरक्ते जलदे दीप्ता विद्युदिवासिते। तथा गतां समुत्पत्य सपत्न्यस्ता भृशातुराः पर्यवस्थापयामासुः रुदन्त्यो रुदतीं भृशम्। न ते सुविदिता देवी लोकानां स्थितिरध्रुवा दशाविभागपर्याये राज्ञां चञ्चलया श्रिया।
इत्येवम् उच्यमाना सा सशब्दं प्ररुरोदः स्नापयन्ती त्वभिमुखौ स्तनावस्राम्बुविस्रवैः। एतस्मिन्नन्तरे रामः विभीषणमुवाचः संस्कारः क्रियतां भ्रातुः स्त्रियश्चैता निवर्तय। तं प्रसृतस्ततो रामं श्रुतवाक्यो विभीषणः विमृश्य बुद्ध्या धर्मज्ञः धर्मार्थसहितं वचः रामस्यैवानुवृत्त्यर्थम् उत्तरं प्रत्यभाषत। त्यक्तधर्मव्रतं क्रूरं नृशंसम् अनुतं तथा नाहम् अर्होऽस्मि संस्कर्तुं परदाराभिमर्शिनम्। भ्रातृरूपो हि मे शत्रुः येष सर्वाहिते रतः रावणो नार्हते पूजां पूज्योऽपि गुरुगौरवात्। नृशंस इति मां कामं वक्ष्यन्ति मनुजा भुवि श्रुत्वा तस्या गुणान् सर्वे वक्ष्यन्ति सुकृतं पुनः। तच्छ्रुत्वा परमप्रीतः रामो धर्मभृतां वरः विभीषणम् उवाचेदं वाक्यज्ञो वाक्यकोविदम्। तवापि मे प्रियं कार्यं त्वत्प्रभावाच्च मे जितम् अवश्यन्तु क्षमं वाच्यः मया त्वं राक्षसेश्वरा। अधर्मानृतसंयुक्तः कामं त्वेषनिशाचरः तेजस्वी बलवान् शूरः संयुगेषु च नित्यशः। शतक्रतुमुखैर्देवैः श्रूयते न पराजितः महात्मा बलसम्पन्नः रावणो लोकरावणः। मरणान्तानि वैराणि निर्वृत्तं नः प्रयोजनं क्रियताम् अस्य संस्कारः ममाप्येष यथा तव। त्वत्सकाशाद्दशग्रीवः संस्कारं विधिपूर्वकं प्राप्तुम् अर्हति धर्मज्ञा त्वं यशोभाग् भविष्यसि। राघवस्य वचः श्रुत्वा त्वरमाणो विभीषणः संस्कारेणानुरूपेण योजयामास रावणम्। चितां चन्दनकाष्ठानां पद्मकोशीरसंवृतां ब्राह्म्या संवेशयाञ्चक्रुः राङ्कवास्तरणावृताम्। वर्तते वेदविहितः राज्ञो वै पश्चिमः क्रतुः प्रचक्रूराक्षसेन्द्रस्य पितृमेधम् अनुक्रमम्। वेदिं च दक्षिणप्राच्यां यथास्थानं च पावकं पृषदाज्येन सम्पूर्णं श्रुवं सर्वे प्रचिक्षिपुः। पादयोः शकटं प्रादुः अन्तरूर्वोरुलूखलं दारुपात्राणि सर्वाणि अरणिं चोत्तरारणिम्। दत्त्वा तु मुसलं चान्यत् यथास्थानं विचक्षणाः शास्त्रदृष्टेन विधिना महर्षिविहितेन च तत्र मेध्यं पशुं हत्वा
राक्षसेन्द्रस्य राक्षसाः परिस्तरणिकां राज्ञः घृताक्तां समवेशयन् गन्धैर्माल्यैरलङ्कृत्य रावणं दीनमानसाः विभीषणसहायास्ते वस्त्रैश्च विविधैरपि लाजैश्चावकिरन्ति स्म बाष्पपूर्णमुखास्तदा ददौ च पावकं तस्य विधियुक्तं विभीषणः स्नात्वा चैवार्द्रवस्त्रेण तिलान् दूर्वाभिमिश्रितान् उदकेन च सम्मिश्रान् प्रदाय विधिपूर्वकम् प्रदाय चोदकं तस्मै मूर्ध्ना चैनं नमस्य च तास्त्रियोऽनुनयामास सान्त्वमुक्त्वा पुनः पुनः गम्यतामिति ताः सर्वाः विविशुः नगरं तदा प्रविष्टासु च सर्वासु राक्षसीषु विभीषणः रामपार्श्वम् उपागम्य तदा तिष्ठद्विनीतवत् रामोऽपि सह सैन्येन ससुग्रीवः स लक्ष्मणः हर्षं लेभे रिपुं हत्वा यथा वृत्रं शतक्रतुः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 1400तमः सर्गः।